सर्पा सूक्तम काल सर्प योग निवारण हेतु नित्य इस स्तोत्र का पाठ करें। सर्प सूक्तम ब्रह्मलोकेषु ये सर्पाः शेषनाग परोगमाः नमोस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। इंद्रलोकेषु ये सर्पाः वासुके प्रमुखादयः नमोस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। कद्रवेयश्च ये सर्पाः मातृभक्ति परायणा नमोस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। इंद्रलोकेषु ये सर्पाः तक्षकाः प्रमुखादयः नमोस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। सत्यलोकेषु ये सर्पाः वासुकेन च रक्षिताः नमोस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। मलये चैव ये सर्पाः कर्कोटक प्रमुखादयः नमोस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। पृथिव्यां चैव ये सर्पाः ये साकेतवासिता नमोस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। सर्वग्रामेषु ये सर्पाः वसन्ति सुसञ्चिता नमोस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। समुद्रतीरे ये सर्पाः जलवासिनः नमोस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। रसातलेषु ये सर्पाः अनन्तादि महाबला नमोस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। नमोस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। नमोस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। इति सर्पसूक्तं सम्पूर्णम्।